Rama, Deepika. Mrusha कृत्वा गोत्रस्खलनमथा मृषा कृत्वा गोत्रस्खलनमथा मृषा कृत्वा गोत्रस्खलनमथा वैलक्ष्यनमितम् वैलक्ष्यनमितं वैलक्ष्यनमितं मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितम् मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितं मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारम् ललाटे भर्तारं ललाटे भर्तारं चरणकमले ताडयति ते चरणकमले ताडयति ते चरणकमले ताडयति ते ललाटे भर्तारम् चरणकमले ताडयति ते ललाटे भर्तारं चरणकमले ताडयति ते ललाटे भर्तारं चरणकमले ताडयति ते चिरादत्तं शल्यम् चिरादन्तशल्यं चिरादन्तशल्यं दहनकृतमुन्मूलितवता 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 चिरादन्तशल्यं दहनकृतमुन्मूलितवता चिरादन्तशल्यं दहनकृतमुन्मूलितवता चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः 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 किलिकिलितमीशानरिपुणा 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 तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा विषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितम् ललाटे भर्तारम् चरणकमले ताडयति ते चिरादन्तशल्यम् दहनकृतमुन्मूलितवता तुलाकोटिक्वाणः किलिकिलितमीशानरिपुणा मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा मृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा वृषा कृत्वा गोत्रस्खलनमथ वैलक्ष्यनमितम् ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यम् हिमानि हन्तव्यं हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ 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 हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ
हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायान्निद्राणाम् निशायान्निद्राणां निशिचरमभागे च विशदौ निशिचरमभागे च विशदौ निशिचरमभागे च विशदौ निशायान्निद्राणान्निशिचरमभागे च विशदौ निशायान्निद्राणान्निशिचरमभागे च विशदौ निशायान्निद्राणान्निशिचरमभागे च विशदौ वरलक्ष्मीपात्रम् वरलक्ष्मीपात्रं वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिना श्रियमतिसृजन्तौ समयिनां श्रियमतिसृजन्तौ समयिनां वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनाम् वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनाम् सरोजन् त्वत्पादौ सरोजन् त्वत्पादौ सरोजन् त्वत्पादौ जननि जयतश्चित्रमिहकम् मिहकिम् जननि जयतश्चित्रमिह किं जननि जयतश्चित्रमिह किम् सरोजन् त्वत्पादौ जननि जयतश्चित्रमिहकिम् सरोजन् त्वत्पादौ जननि जयतश्चित्रमिह किं सरोजन् त्वत्पादौ जननि जयतश्चित्रमिह किम् हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायान्निद्राणान्निशिचरमभागे च विशदौ वरलक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजन् त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रमद मपदं देवी विपदां कथं नेतं तद्भिः कठिनकमठी कर्परतुलां कथं वा पाणिभ्याम् उपयमनकाले पुरभिदा उपयमनकाले पुरभिदा यदा दायस्तन्यं दृशिदि दयमानेन मनसा निमिषं पदन्ते कीर्तीनां पदन्ते कीर्तीनां पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां प्रपदमपदं देवि विपदां प्रपदमपदं देवि विपदां पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथन्नेतं सद्भिः कथन्नीतं कथन्नीतं सद्भिः कथन्नीतं सद्भिः कठिनकमठी कर्परतुलां कठिनकमठी कर्परतुलां कठिनकमठी कर्परतुलां कथन्नेतं सद्भिः कठिनकमठी कर्परतुलां कथन्नीतं सद्भिः कठिनकमठी कर्परतुलां कथन्नीतं सद्भिः कठिनकमठी कर्परतुलां कथं वा पाणिभ्याम् कथौ वा पाणिभ्यां कथौ वा पाणिभ्याम् उपयमनकाले पुरभिदा उपयमनकाले पुरभिदा
उपयमनकाले पुरभिदा कथं वा पाणिभ्यामुपयमनकाले पुरभिदा कथौ वा पाणिभ्यामुपयमनकाले पुरभिदा कथौ वा पाणिभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तम् यदादायन्यस्तं यदादायन्यस्तं दृशिदि दयमानेन मनसा दृशदि दयमानेन मनसा दृशदि दयमानेन मनसा यदा दायन्यस्तं दृशिदि दयमानेन मनसा यदादायन्यस्तं दृशदि दयमानेन मनसा यदादायन्यस्तं दृशदि दयमानेन मनसा पदन्ते कीर्तेनां प्रपदमपदन्ते विपदां कथन्नेतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशिदि दयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदन्ते विपदां कथन्नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदादायन्यस्तं दृशदि दयमानेन मनसा पदन्ते कीर्तीनां प्रपदमपदन्ते विपदां कथन्नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदादायन्यस्तं दृशदि दयमानेन मनसा नखैर्नाकस्त्रीणां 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 करकमलसङ्कोचशशिभिः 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 नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः नखैर्नाकस्त्रीणां करकमलसङ्कोचशशिभिः तरूणां दिव्यानां तरूणां दिव्यानां हसत इव ते चण्डिचरणौ हसत इव ते चण्डिचरणौ हसत इव ते चण्डिचरणौ तरूणां दिव्यानां हसत इव ते चण्डिचरणौ तरूणां दिव्यानां हसत इव ते चण्डिचरणौ तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः फलानि स्वस्तेभ्यः फलानि स्वस्तेभ्यः किसलयकराग्रेण दधतां किसलयकराग्रेण दधतां किसलयकराग्रेण दधतां फलानि स्वस्तेभ्यः किसलयकराग्रेण दधतां फलानि स्वस्थेभ्यः किसलयकराग्रेण दधतां फलानि स्वस्थेभ्यः किसलयकराग्रेण दधतां दरिद्रेभ्यो भद्रा दरिद्रेभ्यो भद्रां दरिद्रेभ्यो भद्रां श्रियमनिशमन्हाय ददतौ श्रियमनिशमन्हाय ददतौ श्रियमनिशमन्हाय ददतौ दरिद्रेभ्यो भद्रां श्रियमनिशमन्हाय ददतौ दरिद्रेभ्यो भद्रां श्रियमनिशमन्हाय ददतौ दरिद्रेभ्यो भद्रां श्रियमनिशमन्हाय ददतौ दरिद्रेभ्यो भद्रां श्रियमनिशमन्हाय ददतौ
दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिः तरुणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण दधताम् दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिः तरुणान् दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण दधतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिः तरुणान् दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्थेभ्यः किसलयकराग्रेण दधतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ नखैर्नाकस्त्रीणां करकमलसङ्कोच शशिभिः तरुणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण दधतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियम् अनिश माशानुसदृशी ममन्दं सौन्दर्य प्रकर मकरन्दं विकिरति तवास्मिन् मन्दारः स्तबक सुभगे यातु चरणे निमज्जन् मज्जीवः करण चरणैः षट्चरणताम् निमज्जन् मज्जीवः चरण करणचरणैः षट्चरणताम् ददाने दीनेभ्यः ददाने दीनेभ्यः ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशे श्रियमनिशमाशानुसदृशी श्रियमनिशमाशानुसदृशी ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशे ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं सौन्दर्यम् ममन्दं सौन्दर्यं ममन्दं सौन्दर्यं प्रकरमकरन्दौ विकिरितै प्रकरमकरन्दौ विकिरति प्रकरमकरन्दौ विकिरति ममन्दं सौन्दर्य प्रकरमकरन्दौ विकिरति ममन्दं सौन्दर्य प्रकरमकरन्दौ विकिरति ममन्दं सौन्दर्य प्रकरमकरन्दौ विकिरति तवास्मिन् मन्दारः तवास्मिन् मन्दारः तवास्मिन् मन्दारः तबक सुभगे यातु चरणे तबक सुभगे यातु चरणे तबक सुभगे यातु चरणे तवास्मिन् मन्दारस्तबक सुभगे यातु चरणे तवास्मिन् मन्दारस्तबक सुभगे यातु चरणे तवास्मिन् मन्दारस्तबक सुभगे यातु चरणे निमज्जन्मज्जीवः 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 करणचरणैः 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 षट्चरणताम् षट्चरणतां षट्चरणतां करणचरणैः षट्चरणताम् करणचरणैः षट्चरणतां करणचरणैः षट्चरणतां निमज्जन्मज्जीवः करणचरणैः षट्चरणताम् निमज्जन् निमज्जन् निमज्जन्मज्जीव
निमज्जन्मज्जीवः करणचरणैः षच्चरणताम् निमज्जन्मज्जीवः करणचरणैः षच्चरणताम् ददाने दीनेभ्यश्यमनिशमाशानुसदृशे ममन्दं सौन्दर्यप्रकरमकरन्दौ विकिरति ममन्दं सौन्दर्यप्रकरमकरन्दौ विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैः षच्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्दौ विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैः षच्चरणताम् ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी ममन्दं सौन्दर्यप्रकरमकरन्दौ विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणैः षच्चरणताम् ददाने दीनेभ्यश्यमनिशमाशानुसदृशे ममन्दं सौन्दर्यप्रकरमकरन्दं विकिरति अवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जीवः चरणकरणैः षच्चरणताम् पदन्यास क्रीडा परिचयम् इवारब्धुमनसः स्खलन्तस्ते हेलं भवन कलहंसा न जहति अतस्तेषां शिक्षां सुभग मणि मंजीर रणिता छलादाचक्षाणां चरणकमलं चारु चरिते पदन्यास क्रीडा पदन्यासक्रीडा परिचयमिवारब्धुमनसः परिचयमिवारब्धुमनसः पदन्यासक्रीडा परिचयमिवारब्धुमनसः पदन्यासक्रीडा परिचयमिवारब्धुमनसः पदन्यासक्रीडा परिचयमिवारब्धुमनसः हलन्तस्थे खेलम् स्खलन्तस्ते खेलम् भवनकलहंसा न जहति भवनकलहंसा न जहति हलन्तस्ते खेलम् भवनकलहंसा न जहति स्खलन्तस्ते हलन्तस्ते खेलम् स्खलन्तस्ते खेलम् भवनकलहंसा न जहति स्खलन्तस्ते खेलम् भवनकलहंसा न जहति अतस्तेषां शिक्षाम् भगमणिमञ्जीररणिता सुभगमणिमञ्जीररणिता अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता छलादाचक्षाणम् चरणकमलञ्चारुचरिते छलादाचक्षाणां चरणकमलञ्चारुचरिते छलादाचक्षाणं चरणकमलं चारुचरिते छलादाचक्षाणं
చక్షాణం చరణకమలం చారుచరితే పదన్యాసక్రీడా పరిచయమివారబ్ధు మనసః స్ఖలంతస్తే ఖేలం భవన కలహంసాన జహతే అతస్తేషాం శిక్షాం సుభగమణిమంజీరరణితా ఛలాదా చక్షాణం చరణకమలం చారుచరితే పదన్యాసక్రీడా పరిచయమివారబ్ధు మనసః స్ఖలంతస్తే ఖేలం భవన కలహంసాన జహతి అతస్తేషాం శిక్షాం సుభగమణిమంజీరరణితా ఛలాదా చక్షాణం చరణకమలం చారుచరితే పదన్యాసక్రీడా పరిచయమివారబ్ధు మనసః స్ఖలంతస్తే ఖేలం భవన కలహంసాన జహతి అతస్తేషాం శిక్షాం సుభగమణిమంజీరరణితా ఛలాదా చక్షాణం చరణకమలం చారుచరితే పదన్యాసక్రీడా పరిచయమివారబ్ధు మనసః స్ఖలంతస్తే ఖేలం భవన కలహంసాన జహతే అతస్తేషాం శిక్షాం సుభగమణిమంజీరరణితా ఛలాదా చక్షాణం చరణకమలం చారుచరితే గతాస్తే మంచత్వం ద్రుహిణ హరి రుద్రేశ్వర భృతః శివ స్వచ్ఛఛాయా శివః స్వచ్ఛఛాయా ఘటిత కపట ప్రచ్ఛద పటః త్వదీయానాం భాసాం ప్రతిఫలన రాగాః రాగారుణతయా శరీరీ శృంగారో రస ఇవ దృశాం దోగ్ధి కుతుకం గతస్తే మంచత్వం గృహిణ హరిరుద్రేశ్వర భృతః గతాస్తే మంచత్వం ద్రుహిణ హరిరుద్రేశ్వర భృతః గతాస్తే మంచత్వం ద్రుహిణ హరిరుద్రేశ్వర భృతః శివ స్వచ్ఛఛాయా ఘటిత కపట ప్రచ్ఛద పటః శివ స్వచ్ఛఛాయా ఘటిత కపట ప్రచ్ఛద పటః త్వదీయానాం భాసాం ప్రతిఫలన రాగారుణతయా త్వదీయానాం భాసాం ప్రతిఫలన రాగారుణతయా శరీరీ శృంగారో రసైవ దృశాన్ దోగ్ధి కుతుకం శరీరీ శృంగారో రసైవ దృశాన్ దోగ్ధి కుతుకం గతాస్తే మంచత్వం
मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भृतः श्रीवस्वच्छच्छाया घटित कपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रसैव दृशां दग्धे कुतुकम् गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भृतः शिवस्वच्छच्छाया घटित कपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रसैव दृशान्दोग्धिकुतुकम् गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भृतः शिवस्वच्छच्छाया घटित कपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रसैव दृशान्दोग्धिकुतुकम् गतास्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भृतः शिवस्वच्छच्छाया घटित कपट प्रच्छदपटः त्वदीयानां भासां प्रतिफलन रागारुणतया शरीरी शृङ्गारो रसैव दृशां दग्धे कुतुकम् अराळा केशेषु प्रकृति सरला मंद हसिते श्रीशाभा चित्ते दृश दुपल दृशत उपल शोभा कुच तटे विषम तन्वी मध्ये पृथु पृथुः उरसिजा रोह विषये जगत्रातुं शंभोः जयति करुणा काचित् अरुणा काचित् अरुणा अराळाकेशेषु अराळाकेशेषु प्रकृति सरला मंदहसिते प्रकृति सरला मंदहसिते अराळाकेशेषु प्रकृति सरला मंदहसिते अराळाकेशेषु प्रकृति सरला मंदहसिते शिरीशाभा चित्ते शिरीशाभा दृशदुपल शोभा कुचतटे दृशदुपल शोभा कुचतटे शिरीशाभा चित्ते दृशदुपल शोभा कुचतटे शिरीशाभा चित्ते दृशदुपल शोभा कुचतटे भृशन्तन्वी मध्ये पृथुरुरसिजारोह विषये भृशन्तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्रातुं शंभोः जयति करुणा काचिदरुणा जगत्रातुं शंभोर्जयति करुणा काचिदरुणा जगत्रातुं शंभोर्जयति करुणा काचिदरुणा अराळाकेशेषु प्रकृति सरला मंदहसिते शिरीशाभा चित्ते दृशदुपल शोभा कुचतटे भृशन्तन्वी मध्ये पृथुरुरसिजारोह विषये
जगत्रातुं शम्भोर्जयति करुणा काचिदरुणा अराळाकेशेषु प्रकृति सरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशन्तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा अराळाकेशेषु प्रकृति सरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे भृशन्तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा हराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीशाभाचित्ते दृशदुपलशोभाकुचतटे हृषन्तन्वी मध्ये पृथुरुरसिजारोह विषये जगत्त्रातुं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकत करण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनम् इदं रिक्तकुहरं विधिर्भूयो भूयो निबिडयति नूनं तव कृते कराळः कस्तूरी कलङ्कः कस्तूरी कलङ्कः कस्तूरी कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् रजनिकरबिम्बं जलमयं रजनिकरबिम्बं जलमयं कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं करबिम्बं करबिम्बं जलमयम् कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयम् कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः कलाभिः कर्पूरैः कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् मरकतकरण्डं निबिडितं मरकतकरण्डं निबिडितं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितं कलाभिः कर्पूरैर्मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदम् अतस्त्वद्भोगेन प्रतिदिनमिदम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् रिक्तकुहरं रिक्तकुहरम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो विधिर्भूयो भूयो विधिर्भूयो भूयो निबिडयति नूनं तव कृते निबिडयति नूनं तव कृते निबिडयति नूनं तव कृते विधिर्भूयो भूयो निबिडयति नूनं तव कृते विधिर्भूयो भूयो निबिडयति नूनं तव कृते विधिर्भूयो भूयो निबिडयति नूनं तव कृते
कलङ्कः कस्तूरीरजनिकरबिम्बञ्जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डन्निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते कलङ्कः कस्तूरीरजनिकरबिम्बञ्जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डन्निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते कलङ्कः कस्तूरीरजनिकरबिम्बञ्जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डन्निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते कलङ्कः कस्तूरीरजनिकरबिम्बञ्जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डन्निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नूनं तव कृते पुराराते अंतः अंतःपुरमदि अंतःपुरः असि ततः त्वच्चरणयोः पुरारातेरन्तःपुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरल करणानाम् असुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् शतमखमुखाः सिद्धिम् अतुलाम् तवद्वारोपान्तस्थितिभिः अणिमाद्याभिरमराः तवद्वारोपान्तस्थितिभिः अणिमाद्याभिः अमराः पुरारातेरन्तः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः पुरमसि ततस्त्वच्चरणयोः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा सपर्या मर्यादा तरलकरणानामसुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् तवद्वारोपान्तः स्थितिभिरणिमाद्याभिरमराः तवद्वारोपान्तस्थितिभिरणिमाद्याभिरमराः
तावद्वारोपान्तस्थितिभिरणिमाद्याभिरमराः तावद्वारोपान्तस्थितिभिरणिमाद्याभिरमराः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणान् तथा ह्येते नीताश्रतमखमुखा सिद्धि मतुलाम् तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमरा पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादातरलकरणानाम सुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् तावद्वारोपान्तस्थितिभिरणिमाद्याभिरमराः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादातरलकरणानाम सुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलाम् तावद्वारोपान्तस्थितिभिरणिमाद्याभिरमराः पुरारातेरन्तः पुरमसि ततस्त्वच्चरणयोः सपर्यामर्यादा तरलकरणानमसुलभा तथा ह्येते नीताश्रतमखमुखा सिद्धि मतुलाम् तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमरा कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैटभि धनैः महादेवं हित्वा तव सति सतीनाम् अचरमे कुचाभ्याम् आसङ्गः पूर्व कतरो अप्य सुलभः पूर्वकतरो रप्य सुलभः कलत्रं वैधात्रं कलत्रं वैधात्रं त्रं तृङ्गत्रं कलत्रं वैधात्रं कति कति भजन्ते न कवयः कति कति भजन्ते न कवयः कलत्रं वैधात्रं कति कति भजन्ते न कवयः कलत्रं वैधात्रं कति कति भजन्ते न कवयः कलत्रं वैधात्रं कति कति भजन्ते न कवयः यो देवाः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः को वा न भवति पतिः कैरपि धनैः वा न भवति पतिः कैरपि धनैः को वा न भवति पतिः कैरपि धनैः को वा न भवति पतिः कैरपि धनैः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामचरये तव सति सतीनामचरमे महादेवं हित्वा तव सति सतीनामचरमे
महादेवं हित्वा तव सति सती नामचरमे महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः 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 कुरवकतरोरप्यसुलभः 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 कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कलत्तं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कलन्त्रौ वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कलत्रौ वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणीम् आगमविदो हरेः पत्नीं पद्मा हर सहचरीम् अद्रितनयां तुरीया कापित्वं दुरिधिग मनिस्सीम महिमा दुरिधिगम single word duridhigama nissima mahima. Break it in a different way. Duridhigama nissima mahima. Mahamaya Vishwam Brahmayasi Parabrahma Mahishi. Giramahurdevim गिरामाहुर्देवीं Druhina Hagruhini Magamavido द्रुहिणगृहिणीमागमविदो गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरेः पत्नीं पद्मां हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां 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 हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापित्वं तुरीया कापित्वं तुरीया कापित्वं दुरधिगम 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 निस्सीम महिमा निस्सीम महिमा निस्सीम महिमा प्रिया कापित्वं दुरिधिगम निस्सीम महिमा
तुरीया कापि त्वन्दुरधिगमनिः सीममहिमा तुरीया कापि त्वन्दुरिधगमनिः सीममहिमा महामाया विश्वम् महामाया विश्वम् महामाया विश्वम् महामाया विश्वम् महामाया विश्वम् महामाया विश्वम् भ्रमयसि परब्रह्म महिषे भ्रमयसि परब्रह्म महिषी भ्रमयसि परब्रह्म महिषी महामा गिरामाहुर्देवेन्द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसाचरीमद्रितनयां तुरीया कापि त्वं दुरिधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषे गिरामाहुर्देवीन्द्रुहिण गृहिणीमागमविदो गिरामाहुर्देवीन्द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वन्दुरधिगमनिः सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी गिरामाहुर्देवीन्द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वन्दुरधिगमनिः सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषी गिरामाहुर्देवेन्द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसाचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्म महिषे कदा काले मातः कथय कलिता लक्तकरसं पिबेयं विद्यार्थी तव चरण निर्नेजन जलम प्रकृत्या मूकानाम् अपि च कविता कारणतया कदा धत्ते वाणी मुखकमल तांबूल रसताम् कदा काले मातः कदा काले मातः कदा काले मातः कथय कलितालक्तकरसं कथय कलितालक्तकरसं कथय कलितालक्तकरसं कदा काले मातः कथय कलितालक्तकरसं कदा काले मातः कथय कलितालक्तकरसं कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थे तव चरण निन्नेजन जलम् पिबेयौ विद्यार्थी तव चरणनिर्णेजन जलम् पिबेयौ विद्यार्थी तव चरणनिर्णेजन जलम् प्रकृत्या मूकानां प्रकृत्या मूकानाम् अपि च कविता कारणतया अपि च कविता कारणतया अपि च कविता कारणतया प्रकृत्या मूकानाम् अपि च कविता कारणतया प्रकृत्या मूकानामपि च कविता कारणतया प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणी कदा धत्ते वाणी कदा धत्ते
धत्ते वाणी मुखकमलताम्बूलरसताम् मुखकमलताम्बूलरसतां मुखकमलताम्बूलरसतां कदा धत्ते वाणी मुखकमलताम्बूलरसताम् कदा धत्ते वाणी मुखकमलताम्बूलरसतां कदा धत्ते वाणी मुखकमलताम्बूलरसतां कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थे तव चरण निन्नेजनजलम् प्रकृत्यामूकानपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् कदा काले मातः कथय कलितालक्तकरसं पिबेयौ विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्या मूकानामपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसतां कदा काले मातः कथय कलितालक्तकरसं पिबेयौ विद्यार्थी तव चरणनिर्णेजनजलम् प्रकृत्या मुक्तानामपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थे तव चरणनिन्नेजनजलम् प्रकृत्यामूकानामपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधि हरि सपत्नो विहरते रतेः पातिपत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेवः क्षपित पशुपाश व्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् सरस्वत्या लक्ष्म्या सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते विधिहरि सपत्नो विहरते सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रतेः पातिवत्यं रतेः पातिव्रत्यं विधिलयति रम्येण वपुषा शिथिलयति रम्येण वपुषा रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेवः चिरञ्जीवन्नेवः क्षपित पशुपाशव्यतिकरः क्षपितपशुपाशव्यतिकरः चिरञ्जीवन्नेव क्षपित पशुपाशव्यतिकरः चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसं तद्भजनवान्
रसयति रसन्त्वद्भजनवान् रसयति रसन्त्वद्भजनवान् परानन्दाभिक्यं रसयति रसं तद्भजनवान् परानन्दाभिख्यं रसयति रसन्त्वद्भजनवान् परानन्दाभिख्यं रसयति रसन्त्वद्भजनवान् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं तद्भजनवान् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसन्त्वद्भजनवान् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिख्यं रसयति रसन्त्वद्भजनवान् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः परानन्दाभिक्यं रसयति रसं तद्भजनवान् प्रदीपज्वालाभिः दिवसकर नीराजन विधिः सुधा सूतोश्चन्द्रोपल जलल वैरर्घ्य रचनां स्वकीयैर् अंभोभिः सलिल निधि साहित्यकरणम् त्वदीयाभिः वाग्भिः तव जननि वाचां स्तुति प्रियं स्तुतिः इयं स्तुतिरियं प्रदीपज्वालाभिः दिवसकर नीराजन विधिः दिवसकर नीराजन विधिः दिवसकर नीराजन विधिः प्रदीपज्वालाभिर्दिवसकर नीराजन विधिः प्रदीपज्वालाभिर्दिवसकर नीराजन विधिः प्रदीपज्वालाभिर्दिवसकर नीराजन विधिः सुधासूतेश्चन्द्रोपल सुधासूतेश्चन्द्रोपल जललवैरर्घ्यरचना जललवैरघ्यरचना सुधासूतेश्चन्द्रोपल जललवैरर्घ्यरचना सुधासूतेश्चन्द्रोपल जललवैरघ्यरचना सुधासूतेश्चन्द्रोपल जललवैरघ्यरचना स्वकीयैरम्भोभिः सलिलनिधि साहित्यकरणम् सलिलनिधि सौहित्यन सौहिन करेक्ट नीले सलिलनिधि सौहित्यकरणम् सलिलनिधि सौहित्यकरणम् स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणम् स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणम् स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणम्
त्वदीयाभिः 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 वाग्भिः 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 तव जननि वाचां स्तुतिरियम् तव जननि वाचां स्तुतिरियम् तव जननि वाचां स्तुतिरियम् त्वयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरघ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरघ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् ओ वृषाकृत्वा गोत्रस्खलनमथवैलक्षणमिदम् ललाटे भक्तारञ्चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायान्निद्राणां निशिचरमभागे च विशदौ वरलक्ष्मीपात्रं श्रियमतिसुजन्तौ समयिनां सरोजन्त्वत्पादौ जननि जयतश्चित्रमिह किम् पदन्ते कीर्तीनां प्रपदमपदं देवि विपदां कथन्नेतं सद्भिः कठिनकमठीकर्परतुलां कथं वा पाणिभ्यामुपयमनकाले पुरभिदा यदा दायन्यस्तं दृशिदिदयमानेन मनसा नखैर्नाकस्त्रीणां करकमलसङ्कोचशिशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण दधतां दरिद्रेभ्यो भद्रां श्रियमनिशमन्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानसदृशे ममन्दं सौन्दर्यप्रकरमकरन्दौ विकिरति तवास्मिन् मन्दारस्तबकसुभगे यातु चरणे निमज्जन्मज्जेवः करणचरणैः षट्चरणता पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहंसा न जहते अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता छलादाचक्षाणां चरणं कमलं चारुचरिते गतस्ते मञ्चत्वं द्रुहिण हरिरुद्रेश्वर भृतः
शिवस्वच्छाया घटित कपट प्रच्छदपट त्वदीयानां भासां प्रतिफलन रागायां शरीरे शृंगारो रसैव दृशान् दग्धिकुतुकम् अराळाकेशेषु प्रकृति सरला मन्दहसिते शिरीशाभा चित्ते दृशदुपल शोभा कुचतटे दुषन्तन्वे मध्ये पृथुरुरसिजारोह विषये जगत्रातं शम्भोर्जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बञ्जलमयम् कलाभिः कर्पूरैर्मरकतकरण्डन्निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरम् विधिर्भूयो भूयो निबिडयति नोऽनन्तव कृते पुरारातेरन्तः पुरमसि तत्त्वच्चरणयोः सपर्या मर्यादा तरलकरणानामसुलभा तथा ह्येते निशा शतमखमुखा सिद्धि मतुलाम् तावद्वारोपान्तस्थितिभिरणिमाद्याभिरमराम् कलन्तौ वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनामचरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीन्द्रुहिण गृहिणीमागमविदो गिरामाहुर्देवीन्द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरिधिगमनिस्सीममहिमां महामाया विश्वं भ्रमयसि परब्रह्ममहिषीं गिरामाहुर्देवीन्द्रुहिण गृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरिधिगमनिस्सीममहिमां महामाया विश्वं भ्रमयसि परब्रह्ममहिषीं कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिन्नेजन जलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरि सपत्नो विहरते रतेः प्रातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः हरानन्दाभिक्यं रसयति रसं त्वद्भजनवान् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपितपशुपाशव्यतिकरः हरानन्दाभिक्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजन विधिः सुधासूतेश्चन्द्रोपलजलवैलरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधि सौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् प्रदीपज्वालाभिर्दिवसकरनीराजन विधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचां स्तुतिरियम् ॐ